सहस्रमभिनिन्दसायुधं तं गिरिमिकालयदितगोदशसेनमारां धनादिदम्बविधिना जितवामुनिन्दो अन्तेजसा भवतु ते जयमङ्गलानि मारातिरेकमभियोजितसबरतिं गौरं पनालपकमाकमतदयकां कन्ति सुदन्ते विधिना जितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि योजितसबरतिं गौरं पनालपकमाकमतदयकां कान्ति सुदन्ते विधिना जितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि नालागिरिङ्गजवरामतिमात्तभूतां दावागिचक्रमसनीव सुदारुणन्तं मेत्तम्बुसेकविधिना जितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि उकीर्तकागमतिहतसुदारुणन्तं धावन्ति यो जनपतं गुलिमालवन्तम् इति विसङ्कतमनोजितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि हत्वा न कट्टमुदराणि भगाभिनीया चिञ्चाय दुष्टवचनं जनकाय मध्ये सन्तेन सोमविधिना जितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि सत्यं विहायमभिसच्चकवातकेतुं बाधाविरोपितमनं अतियन्दिभूतं पय्यापदीपजलितो जितवामुनिन्दो तन्तेजसा भवतु ते नन्दोयुपनन्दभुजगं विबुधं महीदिं पुत्रेण तेरभुजगेन दमापयन्तो हितोपदेशविधिना जितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि दुर्गावदित्यभुजगेन सुदाटयतां ब्रह्मं विशुद्धिज्योतिमिति भकाविधानं नागदेन विधिना जितवामुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि यथापि बुद्धजयमङ्गलयट्टगाता यो वाचको दिने दिने सरते मतन्ति इतोऽनेकविविधानि च बद्धकानि मोक्षं सुखं अधिगम्यो नरो तपयो एतेन सच्चवच्चेन सत्तिते होतु सर्वदा एतेन सच्चवच्चेन सर्वदुःखविनाशतु सर्वभयविनाशतु सर्वरोगविनाशतु सर्वान्तराय विनाशतु सर्वयुपद्रवविनाशतु एतेन सच्चवच्चेन